इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना कथितं यत् अधुना भारतं कश्मीरतः कन्याकुमारीपर्यन्तं रेलमार्गेण पूर्णतया सम्बद्धम् अस्ति इति। तेन जम्मूकश्मीरप्रदेशयोः चेनाब अंजीसेतोः उद्घाटनमपि कृतम्। कटरा श्रीनगरयोः मध्ये सम्पर्कं कल्पयतः वन्दे भारत एक्सप्रेस इति रेलयानानि अपि प्रधानमन्त्रिणा हरितध्वजप्रदर्शनपूर्वकम् उद्घाटितानि। जम्मूकश्मीरस्य विकासपरियोजनाः भारतस्य एकतायाः दृढ इच्छाशक्तेश्च महदुदाहरणम् अस्तीति तेनोक्तम्। भारतीय रिजर्व बैंक इत्यस्य मौद्रिकनीतिसमितिः अद्य नीतिगत रेपोदराख्ये मूल्ये 50 आधाराङ्कान् न्यूनीकृत्य 5.5% कर्तुं निश्चितवती। अस्य वर्षस्य नीट पीजी इति परीक्षा अगस्त मासस्य 3 दिनाङ्के भविष्यति। अपि च अमेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प आभियान्त्रिकमहद्धनी एलेन मस्क इत्येतयोः मनोविभेदेन टेस्ला संस्थायाः विपणिमूल्येषु $150 बिलियन तोऽपि अधिकं न्यूनीभूय एकदिवसीया बृहत्तमा हानिः सञ्जातास्ति। अथ वार्ताः विस्तरेण। कश्मीरतः कन्याकुमारीपर्यन्तं देशः अधुना रेलमार्गेण सम्बद्धः अस्ति इति वक्तव्यम् अद्य जम्मूकश्मीरस्य कटरानगरे चेनाब अंजिखाद सेतोः उद्घाटनानन्तरं प्रधानमन्त्रिणा नरेन्द्रमोदिना दत्तम्। अवसरेऽस्मिन् सः 46,सहस्रकोटितोऽप्यधिकरूप्यकाणां बहुविधविकासपरियोजनानां शिलान्यासम् उद्घाटनं राष्ट्राय समर्पणञ्च कृतवान्। जनसमूहं सम्बोधयन् सः अवदत् यत् एताः विकासपरियोजनाः जम्मूकश्मीरस्य प्रगतिं नूतनीयां गतिं प्रदास्यन्तीति। सः जम्मूकश्मीरं भारतस्य मुकुटरत्नम् इति वर्णितवान्। चिनाब अंचि-सेतु जम्मूकश्मीरस्य समृद्धेः द्वाररूपेण कार्यं करिष्यतः इति च सः अवोचत्। अद्यतनः कार्यक्रमः भारतस्य एकतायाः दृढ इच्छाशक्तेश्च विशालः उत्सवः अस्ति इति सः अवदत्। उधमपुर, श्रीनगर, बारामूला ये रेल लाइन प्रोजेक्ट ये सिर्फ नाम नहीं है, ये जम्मू कश्मीर के नए सामर्थ्य की पहचान है। भारत के नए सामर्थ्य का जयघोष है। प्रधानमन्त्री इत्यपि अवदत् यत् दुर्भाग्येण अस्मत्प्रतिवेशी देशः मानवतायाः जनसामान्यस्य च जीवनं विरुध्य कार्यमाचरति। सः एप्रिल मासस्य 22 दिनाङ्के पहलगामिति क्षेत्रे घटितघटनायाः उल्लेखमपि कृतवान्। श्रीमोदी अवदत् यत् पाकिस्तानदेशः पहलगामक्षेत्रे मानवीयतया सह कश्मीरियत् इत्यस्योपर्यपि आक्रमणम् अकरोत् इति। पर्यटनक्षेत्रमिदं लक्ष्यीकृत्य तेनोक्तं यत् पर्यटनमिदं कश्मीरीति कुटुम्बकेभ्यः जीविकां प्रददातीति। पाकिस्तान ने पहलगाम में इंसानियत और कश्मीरियत दोनों पर वार किया। उसका इरादा भारत में दंगे कराने का था। उसका इरादा कश्मीर के मेहनतकश लोगों की कमाई को रोकना था। इसलिए पाकिस्तान ने टूरिस्ट पर हमला किया। वो टूरिज्म जो बीते 4-5 साल में लगातार बढ़ रहा था, हर साल यहाँ रिकॉर्ड संख्या में टूरिस्ट आ रहे थे, उसको पाकिस्तान ने निशाना बनाया। श्रीमोदी अद्य जम्मूकश्मीराभ्यां 2 नूतने वन्दे भारतेति रेलयानेऽपि अघोषयत्। चेनाब अंजी-सेतोः उद्घाटनानन्तरं सः स्मारकमुद्राणां चिटिकामुद्राङ्कनानाञ्च विमोचनं कृतवान्। भारतीय रिजर्व बैंक इत्यस्य मौद्रिकनीतिसमितिः अद्य नीतिगत रेपोदराख्ये मूल्ये 50 आधाराङ्कान् न्यूनीकृत्य 5.5% कर्तुं निश्चितवती।
After having reduced the policy repo rate by 100 basis points in quick succession since February 2025, the MPC also decided to change the stance from accommodative to neutral. From here onwards, the MPC will be carefully assessing the incoming data and the evolving outlook to chart out the future course of monetary policy in order to strike the right growth-inflation balance. MPC इत्यस्य अग्रिमोपवेशनम् अस्मिन् वर्षे अगस्त मासस्य 4तः 6 दिनाङ्कपर्यन्तं भविष्यति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। सर्वोच्च न्यायालयेन राष्ट्रिय परीक्षा मण्डलाय अस्य वर्षस्य ऑगस्ट मासस्य 3 दिनाङ्के नीट पीजी इति परीक्षा एकवारमेव कर्तुम् अनुमतिः प्रदत्ता। प्रारम्भे परीक्षा जून मासस्य 15 दिनाङ्के निर्धारिता आसीत्। न्यायमूर्तयः प्रशान्त कुमार मिश्रा तथा ऑगस्टिन जॉर्ज मासिह इत्येतयोः पीठः निर्णयोऽयम् अयच्छत्। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य मध्यैशियायाः राष्ट्रेभ्यः भारताय प्रदत्त समर्थनेन सहैव पहलगामे जघन्य आतङ्क्याक्रमणस्य निन्दायै चापि कृतज्ञतां प्रकटितवान्। नवदिल्ल्यां भारत मध्य एशिया संवादस्य चतुर्थोपवेशनं सम्बोधयन् डॉक्टर जयशंकरः अवदत् यत् मध्यैशियादेशानां कृते भारतदेशः विश्वसनीयः, विकासे सहभागी च वर्तते इति। Our cooperation with Central Asian countries received a quantum boost with Prime Minister Modi's back-to-back visits to all 5 Central Asian capitals in July 2015. Trade, economic and investment ties between us have strengthened significantly over the last decade. We are well connected by multiple direct flights. Our enhanced connectivity facilitates greater two-way tourist flows and businesses. भारत मध्य एशिया संवादे कजाकिस्तान, किर्गिज गणराज्य, ताजिकिस्तान, तुर्कमेनिस्तान, उज्बेकिस्तान इति च देशानां विदेशमन्त्रिणः भागं गृह्णन्ति। भाजपेति दलस्य सांसदस्य रविशंकर प्रसादस्य नेतृत्वे सर्वदलीय प्रतिनिधिमण्डलं जर्मनी देशस्य वर्लिन नगरं प्राप्तम्। प्रतिनिधिमण्डलस्य स्वागतं जर्मनी देशे भारतीय राजदूतः अजीत गुप्ते इत्यनेन कृतं। चर्चासु भारत जर्मनी सम्बन्धानां समाकलनेन सह सामरिक सहभागिता विस्तारः, व्यापार विनिवेशः, रक्षा विज्ञान प्राविधिक गतिशीलता च चर्चाबिन्दुषु प्रमुखभूताः आसन्। सम्प्रति कांग्रेस दलस्य सांसदस्य शशि थरूरस्य नेतृत्वे सर्वदलीय प्रतिनिधिमण्डलं गतरात्रौ वाशिंग्टन नगरे पञ्चराष्ट्राणां यात्रायाः अन्तिमे चरणे अमेरिकी उपराष्ट्रपतिना JD वेन्स इत्यनेन सह मिलितवत्। सर्वदलीय प्रतिनिधिमण्डलस्य सफलतायाः विषये वार्ताहरैः सह वार्तालापं कुर्वन् श्री थरूरः अवदत् यत् प्रतिनिधिमण्डलेन सिन्दूराभियानस्य विषये तस्य आवश्यकता किमर्थम् इत्यस्मिन् विषये च विभिन्नेभ्यः देशस्य स्वसन्देशाः प्रदत्ताः इति। I believe we got our message across about what happened in Pahalgam and about Operation Sindoor and why it was necessary. And secondly, we used the opportunity to reaffirm the importance of relations with India with each of these countries. Everywhere we went, talked about terrorism, we talked about our response, but also our interlocutors were keen on discussing larger issues of cooperation with India, Indian involvement in their development, their involvement, our development. It's been a terrific experience. आतंकवादं विरुध्य भारतस्य पक्षं सुदृढतया संस्थापनानन्तरं 7 बहुदलीय प्रतिनिधिमण्डलेषु अधुना सफलयात्रायाः समापनं कृत्वा 5 प्रतिनिधिमण्डलानि भारतं प्रत्यागतानि सन्ति। अमेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प, आभियान्त्रिकमहद्धनी एलेन मस्क इत्येतयोः मनोविभेदेन टेस्ला संस्थायाः विपणिमूल्येषु $150 बिलियन अधिकस्य मूल्यस्य न्यूनीभूतं मूल्यम् एकदिवसीया बृहत्तमा हानिः सञ्जातास्ति। असमराज्ये जलाप्लावस्य स्थितौ परिष्कारः अस्ति। अधुनापि 16 मण्डलेषु प्रायः 5.5 लक्षाधिकजनाः जलाप्लावेन प्रभाविताः सन्ति। अद्य प्रातः जलाप्लावेन मानवजीवनस्य हानिरिति विषये सूचना नागता। राज्ये जलाप्लावेन प्रभाविताः प्रायः 1400 यावत् ग्रामाः, 2900 हेक्टेयर परिमितं सस्यक्षेत्राणि च
क्षतिग्रस्तानि सन्ति इति वार्ताः।